असाध्यः साधकः स्वामिन् असाध्यं तव किं वद। रामदूतकृपा सिन्धो मत्कार्यं साधय प्रभो। असाध्यः साधकः स्वामिन् असाध्यं तव किं वद। रामदूतकृपा सिन्धो मत्कार्यं साधय प्रभो। असाध्यः साधकः स्वामिन् असाध्यं तव किं वद। रामदूतकृपा सिन्धो मत्कार्यं साधय प्रभो। असाध्यः साधकः स्वामिन् असाध्यं तव किं वद। रामदूतकृपा सिन्धो मत्कार्यं साधय प्रभो। असाध्यः साधकः स्वामिन् असाध्यं तव किं वद। रामदूतकृपा सिन्धो मत्कार्यं साधय प्रभो। असाध्यः साधकः स्वामिन् असाध्यं तव किं वद। रामदूतकृपा सिन्धो मत्कार्यं साधय प्रभो। असाध्यः साधकः स्वामिन् असाध्यं तव किं वद। रामदूतकृपा सिन्धो मत्कार्यं साधय प्रभो। असाध्यः साधकः स्वामिन् असाध्यं तव किं वद। रामदूतकृपा सिन्धो मत्कार्यं साधय प्रभो। असाध्यः साधकः स्वामिन् असाध्यं तव किं वद। रामदूतकृपा सिन्धो मत्कार्यं साधय प्रभो।